स्मृताः। कुत्ससागरा सर्वे सप्तद्वीपा वसुन्धराः। ऋग्वेदो अथयजुर्वेदो सामवेदो अथर्वणः। अङ्गैश्च चैतान् सर्वे कलशान्तु समस्थिताः। आयान्तु मम शान्त्यर्थं दुरितक्षयकारका। गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जले अस्मिन् सन्निधिं कुरु। ओं भोः सर्वतीर्थगङ्गावयामि। ओं भोः सर्वतीर्थगङ्गावयामि। गुं स्वः सर्वतीर्थगङ्गावयामि। भोर्भो स्वः सर्वतीर्थगङ्गावयामि। स्थापयामि पूजयामि नमस्करोमि। इदमासनम् इदमर्चनं श्रीगङ्गाताय देवताभ्यो नमः। गों त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पूर्वारुकमिव वन्दनां मृत्योर्मुक्षीय अमामृत आतु। भस्मपरिकल्पयामि। गन्धद्वारां दुरादृश्य नित्यपुष्टान्तरेषिणि ईश्वरीगं सर्वभूतानां तामियोपक्वये श्रियं दिव्यपरिमळगन्धान् धारयामि। रोचनो रोचमानः शोभनो शोभमानः कल्याणः। हरिद्राचूर्णं समर्पयामि। कुङ्कुमाचूर्णं समर्पयामि। परिमळपत्रपुष्पाणि समर्पयामि। ॐ वनस्पतिरसोत्पन्नो गन्धाढ्यो गन्ध उत्तमाः। आग्रे सर्वदेवानां वा सन्मुद्रां प्रदर्शयामि। ॐ किरीटा कुण्डला वनमाला श्रीमास्तम्मताय देवताभ्यो नमः। मुद्रां च नमस्कारं समर्पयामि। ॐ पूर्वदिशे पश्चिमदिशे उत्तरदिशे दक्षिणदिशे ऊर्ध्वदिशे ॐ देवता सम्प्रोक्ष्य पूजपरिगृह्णानि सम्प्रोक्ष्य दीपं लक्ष्मीदेवतां सम्प्रोक्ष्य सर्वतः सम्प्रोक्षयेतो शेषं विसृज्य। ॐ श्रीं दीपदेवताभ्यो नमः। निरातनाहमेरणाय चक्षसे यो पश्चिमतपुनसत्ते भाजेतर उसतीर्वादरः तस्मा अरङ्गभावो यक्षस्याय जन्मद आपो जनातरः। ॐ भूर्भुवस्वः श्रीमास्तं मतायि देवताभ्यो नमः। अत आपो इष्टमन्त्रेण शुद्धोदकेन स्नापयामि। नन्तरे क्षीर अभिषेक स्नानं च करिष्ये। श्रीमास्तं मतायि देवताभ्यो नमः। ॐ भूर्भुवस्वहं। ॐ अत सोमो वा क्षीर ಅಭಿಷೇಕ ಸ್ನಾನಂ ಚ ಕರಿಷ್ಯೆ. ಮನಸ್ಸಿನಲ್ಲಿ ಎಲ್ಲ ಒಳ್ಳೆಯದಾಗುತ್ತೆ ನಮ್ಮ ತಾಯಿ ಅಂದ್ಬಿಟ್ಟು ಕಾಪಾಡವ ಅಂತ ಕೇಳಿಕೊಂಡು ಮಾಡಿ. ಓಂ ಆಪ್ಯಾಯಸ್ವ ಸಮೇತು ತೇ ವಿಶ್ವತಃ ಸೋಮರುಷ್ಣಿಯಂ ಭವಾವಾಜಸ್ಯ ಸಂಗತೆ ಅಪ್ಸು ಮೇ ಸೋಮೋ ಬ್ರಾವಿದಂತರ್ವಿಶ್ವಾನಿ ವೇಸಜಿ ಅಗ್ನಿಂಚ ವಿಶ್ವ ಶಂಭುವಾಮಾಪಶ್ಚ ವಿಶ್ವವೇಸಜಿ ಗೌರೀರ್ವಿಮಾಯ ಸಲಿಲ ಯತ್ತಕ್ಷದೇಕಾಪತಿ ದ್ವಿಪದಿ ಸಾಂಚತುಷ್ಪದಿ ಅಷ್ಟಾಪದಿ ನವಪದಿ ಓಸಿ ಸಹಸ್ರಾಕ್ಷರ ಪರಮೇವನ್ನ. ಓಂ ಭೂರ್ಭುವಸ್ವಃ ಕ್ಷೀರಾಭಿಷೇಕ ಸ್ನಾनं ಸಮರ್ಪಯಾಮಿ. ಮೂಲೇನ शुद्धोदकेन स्नापयामि। अथ दध्ना स्नानं च करिष्ये। ॐ भूर्भुवस्वहं श्रीमास्तं मताय देवताभ्यो नमः। ॐ भूर्भुवस्वहं। ॐ दधिक्रावण्ण अकारिषं ज्येष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत्रेण आयुगं सीतारिषत्। ॐ दधिक्रावण्णो अकारिषं ज्येष्णो रस्वस्य वाजिनः सुरभिनो मुखाकरत्रेण आयुगं सीतारिषत्। ॐ भुवस्वः श्रीमास्तं तायि देवताभ्यो नमः। दध्ना स्नापयं दध्नानन्तर मूलेन शुद्धोदकेन। स्नापयामि। ॐ भुवस्वहं श्रीमास्तम ताई देवताभ्यो नमः। ॐ भूर्भुवस्वहं अतः घृतः स्नानं च करिष्ये। ॐ शुक्रमसि ज्योतिरसि तेजोऽसि देव वत्सवितोत्पुनः त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः। ॐ मधुवातारुतायते मदक्षरन्ते सिन्धवहं माद्वीर्न सन्तोषदि मधुनक्तमुतोषसि मधुमत्पार्थिवगं रजः मधुद्योरस्तु न पितः मधुमानो वनस्पतिर्मधुमागुं अस्तु सूर्यं माद्वीर्गावो भवन्तु नः। ॐ प्रकाभ्यामुसनेवो ब्रुवाणो देवो जनिमा विभक्ति मयोरथ शुचिबन्धुः पावकम् अभ्येतिरेवन्न। ॐ भूर्भुवस्वहं श्रीमास्तं ताय देवताभ्यो नमः। ಓಂ ಸಕ್ಕರೆ ಇದೆಯಾ? ಇಲ್ಲ ಅಲ್ವಾ? ಸಕ್ಕರೆ ಇಲ್ಲ. ಪರವಾಗಿಲ್ಲ. ಓಂ ಅನ್ನಂ ಬ್ರಹ್ಮೇತಿ ವಿಜಾನಾತು ಅನ್ನದೇವ ಕಲ್ವಿಮಾನಿ ಭೂತಾನಿ ಜಾಯಂತಿ ಅನ್ನಂ ತ್ರಯಂ ವಿಸಂತೀತಿ ತಂ ವಿಜ್ಞಾನಂ ಬ್ರಹ್ಮೇತಿ ವಿಜಾನಾತು ಅನಾದೇವ ಕಲ್ವಿಮಾನಿ ಭೂತಾನಿ ಜಾಯಂತೆ ಅನೇನ ಜಾತಾನಿ ಜೀವಂತೆ ಅನ್ನಂ ತ್ರಯಂ ವಿಸಂತೀತಿ ತಂ ವಿಜ್ಞಾನಂ ಬ್ರಹ್ಮೇತಿ ವಿಜಾನಾತ್ ಅನಾದೇವ ಕಲ್ವಿಮಾನಿ ಭೂತಾನಿ ಜಾಯಂತೆ ಆನಂದೇನ ಜಾತಾನಿ ಜೀವಂತಿ ಆನಂದಂ ತ್ರಯಂ ವಿಸಂತೀತಿ ತಂ ವಿಜ್ಞಾನಂ ಬ್ರಹ್ಮೇತಿ ವಿಜಾನಾತ್ ಅನಾದೇವ ಕಲ್ವಿಮಾನಿ ಭೂತಾನಿ ಜಾಯಂತೆ ಆನಂದೇನ ಜಾತಾನಿ ಜೀವಂತಿ. ಓಂ ಭೂರ್ಭುವಸ್ವಃ ಸೋಮಮಾನಃ ಕಲ್ಯಾಣಹಂ ಹರಿದ್ರಾಚೂರ್ಣಂ ಸಮರ್ಪಯಾಮಿ. ಓಂ ಭೂರ್ಭುವಸ್ವಃ ಶ್ರೀಮಾತಂ ಮದಾಯ ದೇವತಾಭ್ಯೋ ನಮಃ. ಓಂ ಕುಂಕುಮಂ ಕಾಂ ಕಾಮಸಂಭವಿ ಕುಂಕುಮೇನ ಸೀತಾದೇವಿ ಪ್ರಾಣಮಂಗಳಾದೀಪಂ ತ್ರೈಲೋಕ್ಯಂ ತಿಮಿರಾಪಹಂ ಭಕ್ತಿದೀಪಂ ಶ್ರೇಯಸ್ಯ ತ್ರಾಯಿಮಾಂ ನರಕೋದ್ಭವಾಯ ದಿವ್ಯಜ್ಯೋತಿಃ ನಮೋಸ್ತು ತೇ. ಓಂ ಭೂರ್ಭುವಸ್ವಃ ಶ್ರೀಮಾಸ್తం ಮತಾಯ ದೇವತಾಭ್ಯೋ ನಮಃ. ಶುಭಾಭ್ಯಾಂ ಪೂರ್ವಸಂಕಲ್ಪಿತಪ್ರಕಾರೇಣ ಏವಂ ಗುಣವಿಶೇಷಣ ವಿಶಿಷ್ಟಾಯಾಂ ಅಸ್ಯಾಂ ಸುತಸ್ಯ ಯಜಮಾನಸ್ಯ ಹೆಸರು ಸುಶೀಲಮ್ಮ ರಂಗಸ್ವಾಮಿ. ಒಬ್ಬರು ಇರು ರಂಗಸ್ವಾಮಿ ಸುಶೀಲಮ್ಮ ಅಷ್ಟೇ. ರಂಗಸ್ವಾಮಿ ನಾಮಧೇಯಸ್ಯ ಸುಶೀಲಮ್ಮ ನಾಮ್ಯಾಃ ಸಹ ಕುಟುಂಬಸ್ಯ ವಿಜಯವೀರ್ಯ ಆಯುರಾರೋಗ್ಯ ಐಶ್ವರ್ಯಾಭಿವೃದ್ಧ್ಯರ್ಥಂ ಶ್ರೀಮಾಸ್ತಮ್ಮತಾಯ ದೇವತಾ ಪ್ರೀತ್ಯರ್ಥಂ ಓಂ ಪ್ರಕೃತೇರ್ಮ ವಿಕೃತೇರ್ಮ ವಿದ್ಯಾಯೇರ್ಮ ಸರ್ವಭೂತಪ್ರದಾಯೇರ್ಮ ಶ್ರದ್ಧೇರ್ಮ ವಿಭೂತ್ಯೇರ್ಮ ಸುರಭ್ಯೇರ್ಮ ಪರಮಾತ್ಮಿಕೇರ್ಮ ವಾಚೇರ್ಮ ಪದ್ಮನಿಯಾಯೇರ್ಮ ಪದ್ಮಾಯೇರ್ಮ ಶುಚೇರ್ಮ ಸ್ವಾಹಾಯೇರ್ಮ ಸ್ವಾದಾಯೇರ್ಮ ಸದಾಯೇರ್ಮ ಧಾನ್ಯೇರ್ಮ ಹಿರಣ್ಯಾಯೇರ್ಮ ಲಕ್ಷ್ಮೀರ್ಮ ನಿತ್ಯಪುಷ್ಟಪ್ರದಾಯೇರ್ಮ ನೇರ್ಮಹಂ ಶ್ರೀಮಾಸ್ತಮ್ಮತಾಯ ದೇವತಾಭ್ಯೋ ನಮಃ. ಓಂ ಭೂರ್ಭುವಸ್ವಹಂ ಓಂ ದೇವಂ ತರ್ಪಯಾಮಿ ಬ್ರಹ್ಮದೇವಂ ತರ್ಪಯಾಮಿ ಸರ್ವಂ ದೇವಂ ತರ್ಪಯಾಮಿ. पृथिवीदेवं तर्पयामि। तर्पायुक्ता उत्तरचण्डेश्वर निर्वल्ल सज्जे त्वं प्राणाय स्वः पानाय स्व व्यानाय स्व उदानाय समानाय स्व ब्रह्मणे स्वः नैवेद्यं निवेदयामि। आचमनीं समर्पयामि। हस्तो प्रोक्षणं प्रसिद्धाचमनीं समर्पयामि। पूगीफलताम्बूलं नैवेद्यं निवेदयामि। ॐ भूर्भुवस्वः श्रीमास्तम्मताय देवताभ्यो नमः। ॐ भूर्भुवस्वः। ॐ धनं पूर्वारोकमिव वन्दनां मृत्यो वृक्षीयमामृतात्। ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यव पुतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यां मुतते नमः। यात शिशुशिवतम शिवं बभोवते धनुः शिवासरव्याय तवतयानो रुद्रं मृडयां। याते रुद्रा शिवतनो रघोरा पापा कासिनी तया नस्तनो वा सन्तमया गिरिसन्ताभिचाकशी यामिषुं सन्त अस्ते बिभिरस्तवे शिवां गिरित्रतां कुरु मायुगुं श्री पुरुषं जगतो शिवेन वसचास्व स च वदामनिः यथा नः सर्वमिज्जगतो हयस्मगुं सुमना असतु आद्यवोचदधिवक्ता प्रथमो दैव्यो विशको अहिङ्गश्च सर्वान्नां जम्बयन् सर्वास्तु यतधान्यहं असव्यस्तान्द्रो अरुण उत बभ्रुः सुमङ्गलहं ये चेमागुं रुद्रा अभितो दिक्षुः सितः वैसागुं येडईमहि असव्यो वसत्पतिः नीलग्रीवो विलोहितः उतैनं गोप अदृसन्नदृसन्न उद आर्यहम् उतैनं विश्वभूतानि सदृष्टं मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडसे। अतो ये अस्य विश्वभूतानि पादव्य उदयपुरुषः साधो। ॐ भूर्भुवः ब्रह्मा गुरुविष्णुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। वागर्ता सम्प्रोक्तो वागर्ता प्रतिपत्तये जगतः पितरो वन्दो पार्वती परमेश्वरो सरस्वती नमस्तुभ्यं हृदये कामनामङ्गलादीपं त्रैलोक्यं तिमिरापहं भक्तिदीपं प्रयच्छामि समर्पयामि। गणपति देवताभ्यो नमः। ॐ पूर्वस्वय विद्महे महावराय धीमहि तन्नो प्रचोदयात्। श्रीमहात्मकाय देवताभ्यो नमः। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी गौरी नारायणी नमोऽस्तुते। मास्तम्बताय देवताभ्यो नमः। ॐ भूर्भुवस्वहं शुभाभ्यां पूर्वसङ्कल्पिताप्रकारेण एवं गुणविशेषणविशिष्टायां तस्यां मास्तम्म प्रचोदयात्। श्रीमास्तम्मताय देवताभ्यो नमः। ॐ उमायै नमः, महेश्वर्यै नमः, काळ्यै नमः, गिरिजायै नमः, शङ्कर्यै नमः, पार्वतीयै नमः, चण्डिकायै नमः, गौर्यै नमः, जगन्मात्रे नमः, शिवप्रियायै नमः, चन्द्रचूडायै नमः, त्रिनेत्रायै नमः, साम्भव्यै नमः, सिंहवाहिन्यै नमः, गजासेनान्यै नमः, लोकपूजितायै नमः, भयङ्कर्यै नमः, वेदमात्रे नमः, गायत्रायै नमः, विश्वधार्यै नमः, आत्मरूपिण्यै नमः। ओम कात्यायिने नमः महामायी सत्ये नमः रूपिण्ये नमः अनेकरूपिण्ये नमः भद्राय नमः आर्याय नमः पंडाय नमः अंबिकाय नमः अनंताय नमः सौम्याय नमः सर्वण्ये नमः भैरवीय।